अद्य इंडोनेशिया देशं प्रति प्रस्थास्यति प्रधानमंत्री नरेंद्र मोदी। आसियान भारत शिखर सम्मेलने अथ पूर्वैशिया शिखर सम्मेलने सहभागितां समाचरिष्यति। G20 शिखर सम्मेलने सहभागितां कर्तुं समागच्छन्ति प्रतिनिधिमण्डलस्य प्रमुखाणां नवदिल्ली आगमनम् आरब्धम्। सम्मेलनात् प्राक् सूचना प्रसारण मन्त्री व्यवस्थाः समीक्षितवान्। राजधान्यां सुरक्षायाः सुदृढाः प्रबन्धाः कृताः सन्ति। तमिलनाडु कर्णाटक राज्ययोः मध्ये कावेरी जलविवादं समाधातुम् अद्य शीर्षन्यायालये वादश्रवणं स्यात्। कर्णाटक प्रशासनं प्रतिदिनं 24,000 क्यूसेक् जलावण्टनं कुर्यात् इत्यस्ति निर्देश याचिका। मध्यप्रदेशस्य खण्डवा स्थले अद्य आरभेत् भाजपा जन आशीर्वाद यात्रा। केन्द्रीय मन्त्रिणः नितिन गडकरी इत्येतस्य अध्यक्षतायां समारम्भः भविष्यति। यात्रायाः मुख्यमन्त्रिणं समेत्य अनेके वरिष्ठाः नेतारः सम्मिलिताः भविष्यन्ति। ब्राजील देशे चक्रवात वृष्ट्या संकटस्थितिः। 22 जनानां मृत्युः। जलौघस्थितिः अस्ति सम्पूर्णे नगरे। अथ क्रीडावार्तायाम् एशिया चषक प्रतियोगितायां सुपर 4 इत्यस्य प्रथमे क्रीडाद्वन्द्वे अद्य पाकिस्तान बांग्लादेशयोः साम्मुख्यम्। विगत क्रीडायां श्रीलंका दलेन अफगानिस्तान दलं धावनाङ्कद्वयेन पराजित्य अन्तिम चतुर्षु स्थानम् अर्जितम्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी 20तमे आसियान भारत शिखर सम्मेलने अथ 18 पूर्वैशिया शिखर सम्मेलने सहभागितां कर्तुम् अद्य सायं इंडोनेशिया देशं गमिष्यति। सम्मेलनद्वयमपि तत्र इंडोनेशिया देशस्य राजधान्यां जकार्ता नगर्याम् एव आयोज्यमानमस्ति। विदेश मन्त्रालयस्य सचिवः सौरभ कुमारः प्रतिपादितवान् यत् 20 आसियान भारत शिखर सम्मेलनं विशिष्टमस्ति, यतोहि गतवर्षे भारत आसियान सम्बन्धानां व्यापक रणनीतिक सहभागितायाः अनन्तरम् एतत् प्रथमं शिखर सम्मेलनम् अस्ति। सम्मेलनावधौ प्रधानमन्त्री आसियान भारत सम्बन्धानां प्रगतिं समीक्षिष्यति अथ रणनीतिम् अधिकृत्य चर्चां करिष्यति। विदेश मन्त्रालयस्य अनुसारम् आसियानेन समं भारतस्य सम्बन्धाः एक्ट ईस्ट इत्येतया नीत्या सममेव व्यापक हिन्द प्रशान्त महासागरपरस्य भारतस्य दृष्टिकोण केन्द्रत्वेन अस्ति। ऐषमः शिखर सम्मेलनस्य विषयः अस्ति आसियान प्रकरणानि विकासस्य केन्द्राणि इति। ध्येयं यत् भारतं पूर्वैशिया शिखर सम्मेलनस्य संस्थापक सदस्यः अस्ति। नवदिल्ल्याम् आयोक्ष्यमाणे G20 शिखर सम्मेलने सहभागितां कर्तुं वैदेशिकानाम् अतिथीनाम् आगमनम् आरब्धम्। अत्र क्रमे नाइजीरिया देशस्य राष्ट्रपतिः बोला टिनुबू इत्येषः राष्ट्रे राजधानीं सम्प्राप्तः प्रथमः राष्ट्राध्यक्षः संवृत्तः। नाइजीरिया देशस्य राष्ट्रपतिः ऐषमः मे मासे कार्यभारं सम्भालितवान् आसीत्, अथ तदीया एषा प्रथमा भारतस्य यात्रा अस्ति। केन्द्रीय मन्त्री नितिनः गडकरी मध्यप्रदेशस्य खण्डवा स्थानात् 5मीं जनाशीर्वाद यात्रां हरितध्वजां प्रदर्श्य समारप्स्यति। भारतीय जनता पार्टीति दलं प्रदेशे जनतायाः आशीर्वादाय 5 जनाशीर्वाद यात्राः करोति। अत्र अवसरे जनतायाः परामर्शाः अपि स्वीक्रियन्ते। परामर्शानाम् आधारेण च भाजपादलं स्वीयं घोषणापत्रं सज्जीकरिष्यति। राज्ये एतस्मिन्नेव वर्षे आयोक्ष्यमाणानि निर्वाचनानि उद्दिश्य भारतीय जनता पार्टीति दलं जनसमर्थनाय प्रयतमानम् अस्ति। चतस्रेणां जनाशीर्वाद यात्राणां शुभारम्भः पूर्वमेव जातः अस्ति। एताः सर्वाः यात्राः सितंबर मासस्य 25 दिनाङ्कं यावत् भोपालं प्राप्स्यन्ति। तद्दिने च प्रधानमन्त्री नरेंद्र मोदी कार्यकर्तृ महाकुंभं संबोधयिष्यति।
तमिलनाडु कर्णाटक राज्ययोः मध्ये कावेरी जलविवादं समाधातुम् अद्य शीर्षन्यायालये वादश्रवणं भविष्यति। शीर्षन्यायालयः अद्य तमिलनाडु प्रशासनस्य तां याचिकाम् अवलम्ब्य वादश्रवणं समाचरिष्यति यत्र तमिलनाडु राज्येन कर्णाटक प्रशासनाय जलाशयेभ्यः प्रतिदिनं 24,000 क्यूसेक् कावेरी जलस्य निकसनपरा याचिका कृता अस्ति। इतः पूर्वं तमिलनाडु प्रशासनेन 25,000 क्यूसेक् जलम् अभियाचितम् आसीत्, परं कर्णाटक प्रशासनेन 3,000 क्यूसेक् जलस्य आवंटनाय एव सहमतिः प्रकटिता आसीत्। तत्रैव न्यायालयेन अत्र 5,000 क्यूसेक् जलावंटनार्थम् अनुमतिः प्रदत्ता आसीत्। शीर्षन्यायालयस्य संविधानपीठेन 70+300 निरसनादेशस्य समाह्वानपरासु याचिकासु वादश्रवणं समाप्तमस्ति। एतमनुच्छेदानुगुणं जम्मूकश्मीरः विशेषस्थितिं प्राप्तवान् आसीत्। अत्र प्रकरणे शीर्षन्यायालयेन स्वीयः निर्णयः सुरक्षितं स्थापितः अस्ति। शीर्षन्यायालयस्य मुख्यन्यायाधीशस्य जस्टिस् DY चन्द्रचूडस्य अध्यक्षतायां खण्डपीठेन प्रकरणे 16 दिनानि यावत् वादश्रवणं समाचरितम् आसीत्। ध्येयं यत् शीर्षन्यायालये प्रकरणेन सम्बद्धाः 20 याचिकाः साम्प्रतमपि लम्बिताः सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः शिक्षकदिवसस्य अवसरे ह्यः नवदिल्ल्याः विज्ञानभवने चितेभ्यः 75 शिक्षकेभ्यः ऐषमः राष्ट्रियपुरस्कारान् प्रदत्तवती। राष्ट्रपतिवर्यया तत्र 50 विद्यालयशिक्षकाः, उच्चशिक्षया सम्बद्धाः 13 शिक्षकाः अथ कौशलविकास उद्यमिता मन्त्रालयेन सम्बद्धाः 12 शिक्षकाः सम्मानिताः। सम्मानितेभ्यः शिक्षकेभ्यः पुरस्काररूपेण प्रमाणपत्रं, 50,000 रूप्यकराशिः, एकं रजतपदकं च प्रदत्तं गतम्। अत्रान्तरे राष्ट्रपतिवर्या अध्यापनक्षेत्रे अथ च राष्ट्रियपुरस्कारप्राप्तकर्तृषु शिक्षकेषु महिलाशिक्षकाणां सहभागितावर्धनस्य आशा प्रकटिता। कार्यक्रमं सम्बोधयन्ती राष्ट्रपतिवर्या तत्र राष्ट्रियशिक्षानीतिं प्रशंसितवती अथ उक्तवती यत् अत्र क्रमे शिक्षकाणां योगदानम् अत्यन्तं महत्वपूर्णम् अस्ति। राष्ट्रीय शिक्षा नीति में एक मजबूत और जीवंत शिक्षा प्रणाली को विकसित करने पर जोर दिया गया है। गुणवत्तापूर्ण शिक्षा प्राप्त करना प्रत्येक बच्चों का मौलिक अधिकार माना गया है। इन लक्ष्यों को प्राप्त करने में शिक्षकों की भूमिका सर्वाधिक महत्वपूर्ण है। हमारी शिक्षा नीति भारतीय संस्कारों और गौरव से जुड़ने को प्राथमिकता देती है। नवदिल्ल्याम् आयोजयिष्यमाणं G20 इति शिखरसम्मेलनम् अवलम्ब्य राजधानी दिल्ली सर्वथा सज्जिता अस्ति। तत्रैव शिखरसम्मेलनस्य प्रसारणार्थं भारतीयलोकसेवा प्रसारिका प्रसारभारती अपि पूर्णरूपेण सन्नद्धा अस्ति। प्रसारभारत्याः CEO इति मुख्यः कार्यकारी अधिकारी गौरवः द्विवेदी संसूचितवान् यत् शिखरसम्मेलनम् अवलम्ब्य सर्वसज्जताः पूर्णाः सन्ति। अत्रान्तरे दर्शकानां कृते प्रत्येकं कार्यक्रमस्य उत्तमतया प्रसारणं प्रसारभारत्याः पक्षतः करिष्यते इति। भारत के लोक सेवा प्रसारक प्रसार भारती के द्वारा इस G20 लीडर्स समिट की वृहद ब्रॉडकास्ट की तैयारियां की गई हैं और पिछले 1 वर्ष लगभग समय में जो भी 60 से अधिक शहरों में 200 से अधिक मीटिंग्स हुई हैं उनका भी काफ़ी विस्तृत कवरेज हमने किया है। मगर ये लीडर्स समिट अलग ही स्केल का कवरेज है। इसमें एयरपोर्ट पे लीडर्स की आमद से लेकर के और राजघाट में जो कार्यक्रम होगा और उसके बाद फिर जो भारत मंडपम में समिट होगा, इन सभी कार्यक्रमों को हम इस बार UHD 4K में रिकॉर्ड कर रहे हैं और दुनिया भर के अलग अलग राज्यों से जो भी ब्रॉडकास्टर्स आ रहे हैं उनको दूरदर्शन के द्वारा ये क्लीन फीड प्रोवाइड की जाएगी। मेरे पीछे आप देख रहे हैं कि ये जो हमारे लगभग 78 कैमरास अलग अलग जगह पर लगेंगे, उनसे आने वाली फीड यहाँ पर हम इस कंट्रोल रूम में उसको इंटीग्रेट करेंगे और उसके आगे फिर सभी लोगों के साथ में उसको शेयर भी करेंगे।
नवदिल्ल्याः सर् गंगाराम चिकित्सालय मार्गस्थिते बालभारती पब्लिक स्कूल इत्याख्येन प्रशासनेतर विद्यालयेन शिक्षक दिवसावसरे भव्यः समारोहः आयोजितः। अत्रान्तरे संस्कृत भाषायां प्रकाशितायाः संस्कृत संवर्धन संरक्षण परायाः संस्कृत सौगन्धिका इत्याख्यायाः संस्कृत पत्रिकायाः द्वितीयाङ्कस्य विमोचनं विद्यालयस्य प्रधानाचार्यस्य श्री LV सहगलस्य करकमलाभ्यां विहितम्। ध्यानास्पदमस्ति यद् विद्यालयद्वारा राष्ट्रिय शिक्षक दिवसस्य अवसरे शिक्षकाणां सम्मानार्थं प्रतिवर्षं भव्यः कार्यक्रमः समायोज्यते। संस्कृतस्य प्रसार प्रचारे छात्रेषु संस्कृतं प्रति रुचि संवर्धनार्थं विद्यालयस्य राष्ट्रव्यापि कार्याणां संकल्पानां च सम्पूर्तये विगतवर्षतः संस्कृत पत्रिकायाः प्रकाशनं प्रारब्धम् आसीत्। G20 इत्यस्मिन् शिखरसम्मेलने सर्वे देशाः स्वीय रिक्थस्य प्रदर्शनमपि करिष्यन्ति इति सुविदितमेव। शिखरसम्मेलने एतस्मिन् भारतस्य रिक्थरूपेण पाण्डुलिपीनां प्रदर्शनं करिष्यते, यस्य समायोजनं राष्ट्रिय पाण्डुलिपि मिशन इत्यस्याः संस्थायाः निदेशकः डॉक्टर अनिर्बान दासः कुरुते। अत्र क्रमे दिल्ली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः अथ च शोध विभागाध्यक्षः प्रोफेसर शिवशंकर मिश्रः महर्षि पाणिनिना कृतायाः अष्टाध्यायी ग्रन्थस्य अत्यन्तं प्राचीनां पाण्डुलिपिं डॉक्टर अनिर्बाण दास वर्यं समर्पितवन्तौ। अवधातव्यमस्ति यत् एतस्याः पाण्डुलिपेः प्रदर्शनं G20 शिखरसम्मेलने करिष्यते। एशिया चषक प्रतियोगितायां सुपर 4 इत्येतेषां स्पर्धाः अद्य आरभन्ते। अन्तिमचतुर्षु तावत् अद्य आरप्स्यमाणे प्रथमे क्रीडाद्वन्द्वे पाकिस्तान बांग्लादेशयोः साम्मुख्यं भवेत्। अवधातव्यं यत् गतक्रीडायां श्रीलङ्कादलेन अफगानिस्तानदलं धावनाङ्कद्वयेन पराजित्य अन्तिमचतुर्षु स्थानम् अर्जितम् आसीत्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।